द्युभिः अस्य प्राणादपानद्यन्तश्चरदिरोचना यक्षन्महिषस्सुवः यत्वा क्रुद्धः परो वपमन्यो नायदवर्त्या सुकल्पमग्ने दत्तव पुनस्त्वोद्दीपजामसि युक्ते मन्युपरो तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनि देवे वसुन्धरा स्यात् वसुधा देवे वासवे ब्रह्मवचदपितृणां श्रोत्रं जक्षुर्मनः देवे हिरण्यगर्भिणे देवे प्रसोवरे सदने सत्यायने सीता समुद्रवते सावित्रे मनो देवे मह्यगे महोधरणे महोद्यधिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रवत्ने व्यापिनि धनसिज इह वायुमते जलशयने श्रियं धाराजा सत्यन्तो परिमेदिने सोपरिधत्तङ्गाय विष्णुपत्नी महेन्द्रे माधवे माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पिणी बृहस्पतिप्रदोधा सा नो मुञ्जन्द्वगोहदः तद्विष्णोः परमं पदगुं तदा पश्यन्ति सूरयः दिवि वचक्षुरादधो तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धरे विष्णोर्यत्पारमं पदम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरयदस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं यादवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वान्रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मा देवी जुहदां कां सोऽस्मितां हिरण्यप्राकारमात्रां जलन्दीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रिया मनसः काममाकोतिं वाचः सत्यमशेमहे पशूनां रूपमन्यस्य मये श्री श्रियदां यशः कर्दमेन प्रजा भूतं ध्रुवन्ते राजावरुणो ध्रुवन्देवो बृहस्पतिः ध्रुवन्त इन्द्रस्सहस्रास्तु धारयतां ध्रुवं ध्रुवं ध्रुवेण हविषा कस्मै देवाधिप्रवन् अयं च ब्रह्मणस्पतिः मुहूर्तस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु तथास्तु Thank you.
Okay, Waira Entertainment, production number one.